नमः सर्वेभ्यः। अस्माकं न्यायवर्गे भवतां सर्वेषां स्वागतम्। अद्यतनविषयः अस्ति आकाशस्य लक्षणं। दीपिकातः अस्माभिः पूर्वं पठितम्। इदानीं न्यायबोधिनीतः वयं पठामः। नमः सर्वेभ्यः। अस्माकं न्यायवर्गे भवतां सर्वेषां स्वागतम्। अद्य आकाशस्य लक्षणं वयं पश्यामः। आकाशस्य लक्षणं दीपिकायाः व्याख्यानम् अस्माभिः दृष्टम्। इदानीं न्यायबोधिनीतः आकाशस्य लक्षणं वयं पश्यामः। आकाशस्य किं लक्षणं तर्हि शब्दगुणकम् आकाशं तच्छैकं विभु नित्यं च आकाशं लक्षयति। शब्दगुणकम् इति गुणपदम् आकाशे शब्दे एव विशेषगुणः इति द्योतनाय, न तु अतिव्याप्तिवारणाय। समवायेन शब्दवत्वमात्रस्य सम्यक्त्वात् तच्छैकम् अनेकत्वे मानाभावात् इति भावः। विभु इति सर्वमूर्तद्रव्यसंयोगित्वं विभुत्वं, मूर्तत्वं च क्रियावत्वं। पृथ्व्यप्तेजो वायु मनांसि मूर्तानि। पृथ्व्यप्तेजो वायवाकाश इति पञ्चकं भूतपदवाच्यं। भूतत्वं नाम बहिरिन्द्रियग्राह्यविशेषगुणवत्वं। तर्हि इदानीम् आकाशस्य लक्षणं शब्दगुणकम् आकाशं तच्छैकं विभु नित्यं च आकाशं लक्षयति। आकाशस्य लक्षणं वदति शब्दगुणकम् आकाशं। तर्हि शब्दगुणकं नाम शब्दः गुणः यस्य तत् आकाशम्। आकाशशब्दः नपुंसकलिङ्गे अपि अस्ति, पुल्लिङ्गे अपि अस्ति। शब्दगुणकम् इति बहुव्रीहिसमासः आकाशस्य विशेषणं। कीदृशम् आकाशं? शब्दः गुणः यस्य तादृश आकाशं। यस्मिन् द्रव्ये शब्दः समवायसम्बन्धेन तिष्ठति तद् द्रव्यम् आकाशम् इति भवति। समवायेन शब्दवत्वम् इति एव पर्याप्तं। तर्हि अत्र समवायसम्बन्धेन शब्दः आकाशे वर्तते इति वदति चेत् पर्याप्तं। तर्हि किमर्थम् अत्र गुणपदं किमर्थं तत्र दत्तं? गुणकम् इति दत्तं। तर्हि किमर्थं गुणपदं तत्र दत्तम् इत्युक्ते अतिव्याप्तिवारणाय वा इति चेत् न। गुणपदं किमर्थं दत्तं? समवायेन शब्दः आकाशे वर्तते, समवायेन शब्दवत्वम् इति एव वयं वदामः चेत् पर्याप्तं। तर्हि किमर्थं गुणपदं दत्तम्? आकाशे शब्दः केवलं गुणः न, अपि तु विशेषगुणः अस्ति। विशेषगुणः अस्ति इति बोधयितुं शब्दगुणकम् इति अत्र उक्तमस्ति। इत्युक्ते शब्दः इति यः गुणः अस्ति तर्हि सः गुणः आकाशे विशेषः गुणः अस्ति। आकाशे अन्यः गुणः नास्ति एव। तर्हि केवलम् एकः एव गुणः अस्ति, शब्दः इति गुणः, विशेषगुणः अस्ति आकाशे। तद् बोधयितुम् अत्र न्यायबोधिनीकारः तत्र किम् अस्ति, तत्र अन्नम्भट्टेन गुणशब्दस्य प्रयोगः कृतः अस्ति। तर्हि आकाशस्य गुणाः के इति चेत् एकः एव गुणः वर्तते, एकत्वं। तच्छैकम् इति आकाशम् एकमेव अस्ति। कुतः इति चेत् अनेकत्वे मानाभावात्। आकाशं बहुविधम् अस्ति इति वक्तुं तत्र प्रमाणं किमपि नास्ति। आकाशः एकः एव इति अङ्गीकर्तव्यं। यतोहि बहुत्वम् इति द्योतयितुं बोधयितुं किमपि प्रमाणं नास्ति। आकाशः विभुत्वम् अस्ति। तर्हि आकाशः विभुपदार्थः। तर्हि इदानीं विभुः नाम किं? विभुत्वस्य लक्षणं किं? तदर्थम् अत्र उक्तमस्ति सर्वमूर्तद्रव्यसंयोगित्वं विभुत्वं। सर्वमूर्तद्रव्यसंयोगित्वं विभुत्वं। येषां द्रव्याणां परिमाणं परिच्छिन्नं मूर्तम् अस्ति, तैः सह यस्य
नित्यसंयोगः भवति तद् विभु इति कथ्यते। इत्युक्ते तत्र परिच्छिन्नं नाम यस्य परिमाणं परिच्छिन्नं वर्तते तद् विभु। इत्युक्ते परिच्छिन्नत्वं नाम असर्वगतत्वम्, इत्युक्ते सीमितपरिमाणवत्वं। यस्य द्रव्यस्य परिमाणं सीमितं वर्तते देशतः कालतः, तदेव परिच्छिन्नं भवति। यत् सर्वत्र न व्याप्नोति तत् परिच्छिन्नं। तर्हि विभुद्रव्याणि यथा आकाशः, कालः, दिक्, आत्मा सर्वगतानि सन्ति, अतः तानि अपरिच्छिन्नानि, तानि विभुद्रव्याणि इति वयं वदामः। एतद् विपरीतं यत् सर्वगतं नास्ति तद् परिच्छिन्नं। तर्हि मूर्तत्वं च क्रियावत्वं, यस्मिन् क्रिया वर्तते, यस्मिन् क्रिया सम्भवति तद् मूर्तं। तर्हि न्यायशास्त्रे परिच्छिन्नद्रव्यम् एव मूर्तद्रव्यं, यस्य सर्वगतत्वं नास्ति, सीमितपरिमाणं वर्तते। तर्हि 9 द्रव्याणि सन्ति, तेषु द्रव्येषु 5 द्रव्याणि परिच्छिन्नानि, यथा पृथ्वी, अप्, तेजः, वायुः, मनः। एतानि परिच्छिन्नानि। परिच्छिन्नं नाम असर्वगतत्वं, क्रियावत्वं। तादृशं तु पृथ्वी, अप्, तेजः, वायुः, मनः। अपरिच्छिन्नत्वं, विभुत्वं, मूर्तत्वम् एतेषु पञ्चसु वर्तते। पृथ्वी, अप्, तेजः, वायुः, मनः। मूर्तत्वं, क्रियावत्वं, अपरिच्छिन्नं विभुत्वं नाम सर्वमूर्तद्रव्यसंयोगित्वं। सर्वमूर्तद्रव्यैः सह यस्य संयोगः वर्तते तद् द्रव्यं मूर्तं। यथा आकाशः, कालः, दिक्, आत्मा, एतानि विभुद्रव्याणि इति वयं वदामः। तर्हि विभुत्वस्य लक्षणम् अस्ति सर्वमूर्तद्रव्यसंयोगित्वं। तर्हि आकाशकालदिग् आत्मा इति विभुद्रव्याणि, एतेषां सर्वमूर्तद्रव्यैः सह मूर्तद्रव्यैः सह संयोगः वर्तते। अर्थात् विभुत्वं नाम येषां द्रव्याणां परिमाणं परिच्छिन्नं वर्तते, मूर्तं वर्तते, तैः सह यस्य नित्यसंयोगः भवति तद् विभु इति वयं वदामः। तर्हि इदानीम् अत्र मूर्तत्वं, विभुत्वं, मूर्तत्वम् इत्युक्ते यस्मिन् क्रिया भवति, विभुत्वम् इत्युक्ते सर्वगतत्वं, सर्वत्र वर्तते, क्रिया नास्ति। तर्हि इदानीं विभुत्वं मूर्तत्वम् अनयोः भेदः कः इति ज्ञातं। मूर्तत्वं च क्रियावत्वं, यस्मिन् चलनं सम्भवति तद् मूर्तं। पृथ्वी, अप्, तेजो, वायु, मनांसि मूर्तानि। इदानीं मनः अपि मूर्तं द्रव्यं। मनः अनुपरिमाणवत्वात् मूर्तं। मनः तु पञ्चभूतानि न सन्ति, परन्तु मनः मूर्तं द्रव्यं, यतः तत्र परिच्छिन्नपरिमाणं वर्तते। इदानीं भूतत्वं नाम किं? भूतत्वं पृथ्वी, अप्, तेजो, वायु, आकाश इति पञ्चकं भूतपदवाच्यम् इति। एतेषां पञ्चानां भूतत्वं, पञ्चभूतानि इति वयं वदामः। तर्हि भूतत्वं नाम बहिरिन्द्रियग्राह्यविशेषगुणवत्वं। तर्हि बहिरिन्द्रियैः चक्षुः, श्रोत्रं, घ्राणं, रसनं, त्वक् इति बहिरिन्द्रियाणि, तैः यस्य इन्द्रियैः, बहिरिन्द्रियैः यस्य विशेषगुणः गृह्यते तद् भूतद्रव्यं। तर्हि पञ्चभूतानि पृथ्वी, अप्, तेजो, वायव, आकाश इति पञ्चकम् इति। एतेषां पञ्चभूतानि इति नाम। तर्हि आकाशस्य लक्षणं शब्दगुणकम् इति अत्र उक्तम्। आकाशम् इति एव द्रव्यं। विभुत्वं नाम सर्वमूर्तद्रव्यसंयोगित्वम्। आकाशः, कालः, दिक्, आत्मा इति विभुद्रव्याणि। मूर्तत्वं नाम क्रियावत्वं। पृथ्वी, अप्, तेजो, वायुः, मनः।
भूतत्वं नाम बहिरिन्द्रियग्राह्यविशेषगुणवत्वं पृथ्व्यप्तेजवायुः आकाशम् इति भूतानि पञ्चभूतानि इति अत्र आकाशस्य लक्षणमुक्तं शब्दगुणकम् आकाशं गुणपदं विशेषगुणस्य बोधनाय इति अत्र स्पष्टीकृतम् अस्ति इति अत्र न्यायबोधिन्याः व्याख्यानम् इदानीम् अस्माभिः दृष्टम्। धन्यवादः, नमस्कारः।